ठीक है टाटा। ओम पवित्रः पवित्रो वा सर्वावस्थान्तोऽपि वायः स्मरे पुण्डरीकाक्षं स्वाह्याभ्यन्तरासुतिः पुण्डरीकाक्षात् पुनातः कस्तूरी कृतं नलाटस्तरे कौस्तुभं नासाकरे परमोत्तम प्रफलेनोकरे कुन्दरं सर्वाङ्गे हरिचन्दनं कुलदण्डं देवमुक्तावले भोगस्ते प्रवेशितो विजयते गोपालचूडामणिः ओम स्वस्ति नः इन्द्रो वृद्धस्रवाः सिद्धराः प्रोकाः विश्ववेदाः सस्यस्ताक्षो ओम दुर्गादेव्यै नमः ध्यानं समर्पयामि भद्रं कर्णेभिः श्रृणयामदेवावत्रं वसेमाचर्यत्राः स्थिरैरङ्गै दृष्टुवागुं सुतनो विर्वसेमहिदेवहितं जलायुः शुद्धश्रीमन्महागणाधिपतये नमः अत्र जलस्नानं शुद्धोदकजलस्नानं ओम पादे होपाद्यमस्ते होरमुखे सुवाचनं सर्वाङ्गे स्नानीयां जलं समर्पयामि शुद्धोदकजलस्नानं समर्पयामि ईश्वरीं सर्वभूतानां ताम्योपावय ब्रह्माच्युताशास्त्रस्य परमेश्वरः धूपमाघरापयामि वनस्पति गन्धोत्तमाघरया सर्वदेवानां धूपोऽयं प्रतिगृह्यतां वा धूपमाघरापयामि दुर्गादेवी यानि पापानि निर्माणं सर्वाणि कातानि सर्वाणि नश्यन्ति कृष्णान् प्रेमरे ये तीर्थानि कृतन्ति सर्वाणि अंदर बैठे साईं बाबा की पूजा कर दीजिए स्टेज में। ओम नारायणाय रामचंद्राय श्रीरघुनाथाय नाथाय शिवाय उदयनाय रामाय ईश्वराय रामाय सुमते रामेणाय नामाय कारिं नमः। ओम श्री साईनाथाय नमः। नित्यानंदकोटि ध्यानं समर्पयामि ज्ञानार्थे आसनार्थे गन्धाक्षपुष्पाणि समर्पयामि। ओम श्री साईनाथाय नमः। गन्धचन्दनादिकं समर्पयामि माल्याभूषणे सुगन्धेन मालक्यानिलेत्रोहम्यानिकार्पूजार्थं पुष्पं प्रतिगृह्यतां धूपं माघरापयामि वनस्पतिर्स्वर्भूतो गन्धाढ्यो गन्धोत्तमाघ्रया सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपं माघरापयामि। सदयारार्तिक्यं मारिवं सिंधुपात्रे सुरवरसाकाले लिखदेरगृहेद्वासारणाश्रकालं तदपितरुणानामीशपारण्याति कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। आराधितं समर्पयामि आवाहित देवताभ्यो नमः। हो गया